सीमन्तोन्नयन संस्कारेण संस्करिष्यमाणः ओं वृद्धिं भवन्तो ब्रुवन्तो वृद्ध्यतां कर्मणे वृद्धि ओं वृद्धिं भवन्तो ब्रुवन्तो वृद्ध्यतां वृद्धिः समृद्धि ओं वृद्धिं भवन्तो ब्रुवन्तो वृद्ध्यतां वृद्धिः समृद्धि आपोहिष्टामयो भुवस्तानमूर्जे दधातन महेरणाय चक्षसे यो वश्यवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जन्मधा आपो जनयथा जनः ओं हिरण्यवर्णाश्रुतयः पावकायासु जातः कश्यपो यास्मिन्द्रः अग्नीयागर्भं दधे विरूपास्तान आपश्यद्बुद्ध्यो न भवन्तु या सान्द्राजावरुणो याति मध्ये सत्यान्विते अवपश्यं जनानां मधुस्तुतस्तुजयो याः पावकास्तान आपश्यद्बुद्ध्यो न भवन्तु या तां देवादिविशृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति या पृथिवीं पयसों दन्ति शुक्रास्तान आपश्यद्बुद्ध्यो न भवन्तु शिवेन माजक्षुषा पश्यदा पश्यमया तन्मोपस्थितत्वजन्मे तद्वागुम् अग्निगुं रक्षसुदो हुवेवो मयि वर्जो बलमो योनिषश्च पवमानस्तु वर्जनः पवित्रेण विचर्षणिः यः पोतात पुनातु मा पुनन्तु मादेव जनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीप्यते अग्ने क्रत्वा क्रतो गुम्रनो यत्ते पवित्रमर्चिषि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागातु यस्यै बह्वीस्तनुवो वीतपृष्ठाः तयामदं तत्सदमाद्येषु वयगृह्यामपतयोरयीणां वैश्वानरो रश्मिभिर्मा पुनातु वातः प्राणेने शिरोमयो भूः या वा पृथिवी पयसा पयोभिः ऋतावरी यज्ञे मा पुनीतां बृहद्भिः सवितस्त्रुभिः वरिशिष्ठैर्देवमन्मभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनत येनापो दिव्यङ्कषः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संभृतगुं रसं सर्वगुं सपूतमश्नाति स्वरितं मातरिष्वना पावमानीर्यो अध्येति ऋषिभिः संभृतगुं रसं तस्मै सरस्वती दुहे क्षीरगुं सर्पिर्मधूदकं पावमाने स्वस्त्ययने सुदुगाहि पयस्पतिः ऋषिभिः संभृतो रसः ब्राह्मणेष्वमृतगुं हितं पावमानेर्दिशन्तु नः इमं लोकमधो अमुं कामान् समर्थयन्